नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी कोळिकोड मण्डलस्य बेपूर् नौनिस्थानात् लक्षद्वीप समूहस्य आन्ध्रोत् नौनिस्थानं प्रति अतिवेगमहानौकायाः प्रवर्तनं सज्जमिति नौकाधिकृताः निवेदयन्ति स्म। वर्षकालात् परम् ऑगस्ट मासस्य 15 दिनात् परमेव सेवनकाल आरम्भः। द्वीपसमूहस्य यात्रिकान् पर्यवेक्षकान् च उद्दिश्य एव नूतनसंरम्भः आरभते इति नौकासङ्घमेधावी डॉक्टर सुन्दरदास पोन्नुस्वामी निवेदयति स्म। युगपत् 500-200 यात्रिकान् वोढुं यानं पर्याप्तं भवतीति नौकासङ्घः प्रस्थौत्। बेपूर् नौनिस्थानात् आन्ध्रोत् नौनिस्थानं प्रति प्रतिवारं 6 यात्रासेवनानि भवेयुः। 24 नोटिकल् जवेन 5 घण्टा समये आन्ध्रोत् नौनिस्थाने आगन्तुं शक्यते। केन्द्र शिप्पिङ्ग् गतागतसङ्घस्य अनुमतिः एतदर्थं लब्धा च। 100 कोटि रूप्यकाणाम् इयं पद्धतिः भाविनी लक्षद्वीप समूहस्य पर्यटनमेखलासु आकर्षकत्वं भवेदिति कथ्यते। सैनिकक्षेमसङ्घस्य प्रधानसचिवः कार्षिकसर्वकलाशाला उपकुलपतिश्च श्री बी अशोकन् महोदयः केरळसर्वकारः कर्मविलम्बनं कृतवान् अस्ति। सर्वकारस्य नयान् विमर्शयति। अनुमतिं विना माध्यमसङ्घैः साकं व्यवहारं कृतमिति कारणमेव सर्वकारः उन्नयति। सामूहिकमाध्यमद्वारा अभिमुखे च केरळसर्वकारस्य नयान् विमर्श्य IAS उद्योगस्थेन पालनीयसेवनव्यवस्थाः लङ्घितवान् च इति कर्मविलम्बनस्य निदानम्। अतीत सार्ध एकवर्षादारभ्य श्री अशोक महोदयस्य केरळसर्वकारस्य च मिथः सङ्कीर्णप्रश्नानि सन्ति। वरिष्ठं IAS उद्योगस्थं तं कनिष्ठपदव्यां प्रेषयितुकामं सर्वकारं विरुद्ध्य सः न्यायालयात् अनुकूलविधिं सम्पादितवान् च। धन्यवादः।